हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 41 श्लोका 7 गृहेषु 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 ते कोमलरूपहास ते कोमलरूपहास ते कोमलरूपहास मिथः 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 गृहेषु ते कोमलरूपहासमिथः गृहेषु ते कोमलरूपहासमिथः गृहेषु ते कोमलरूपहासमिथः कथा संकुलिताः कथा संकुलिताः कथा संकुलिताः कमन्यः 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 कथा संकुलिताः कमन्यः कथा संकुलिताः कमन्यः कथा संकुलिताः कमन्यः गृहेषु ते कोमलरूपहासमिथः कथा संकुलिताः कमन्यः गृहेषु ते कोमलरूपहासमिथः कथा संकुलिताः कमन्यः गृहेषु ते कोमलरूपहासमिथः कथा संकुलिताः कमन्यः वृत्तेषु कृत्येषु वृत्तेषु कृत्येषु वृत्तेषु कृत्येषु भवत् निरीक्षा भवत् निरीक्षा भवन्निरीक्षा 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 वृत्तेषु कृत्येषु भवन्निरीक्षा वृत्तेषु कृत्येषु भवन्निरीक्षा वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः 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 प्रति अहन् अति अनन्दन् प्रति अहन् अति अनन्दन् प्रत्यहमत्यनन्दन् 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 समागताः प्रत्यहमत्यनन्दन् समागताः प्रत्यहमत्यनन्दन् वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहास मिथः कथा संकुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहासमिथः कथा संकुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहासमिथः कथा संकुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहासमिथः कथा संकुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहासमिथः
कथासङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागता प्रत्यहमत्यनन्दन् गृहेषु ते कोमलरूपहासमिथः कथासङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन्